ढं ढं डढं ढं डढं ढं डढं ढं डडक्कानिनादनवताण्डवाडब्बरं। तद्धिम्मितकधिम्मिदिद्धिम्मिदिमिधिम्मि सङ्गीतसाहित्यसुमकमलपम्बरम्। ओंकार ग्रींकार श्रीकार ऐंकार मन्त्रबीजाक्षरं मञ्जुनाथेश्वरं। ऋग्वेदमाद्यं यजुर्वेदवेद्यं सामप्रगीतम् अधर्मप्रभातं। पुराणेतिहासं प्रसिद्धं विशुद्धं प्रपञ्चैकसूत्रं विशुद्धं सुसिद्धं। नकारं वकारं सिकारं वकारं यकारं निराकार साकार सारं। महाकालकालं महानीलकण्ठं महानन्दनन्दं महाट्टाट्टहासं। जटाचूटरङ्गैकगङ्गासुचित्रं ज्वलद्रुद्रनेत्रं सुमित्रं सुगोत्रं। महाकाशभासं महाभानुलिङ्गं महाभ्रतृवर्णौ सुवर्णौ प्रवर्णौ। सौराष्ट्रसुन्दरं सोमनाथेश्वरं। श्रीशैलमन्दिरं श्रीमल्लिकार्जुनं। उज्जैनिपुरमहाकालेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरं अमरलिङ्गेश्वरं वामलिङ्गेश्वरं काशीविश्वेश्वरं परं ग्लिष्णेश्वरं त्र्यम्बकादेश्वरं नागलिङ्गेश्वरं श्रीकेदारलिङ्गेश्वरं अग्निलिङ्गात्मकं ज्योतिलिङ्गात्मकं वायुलिङ्गात्मकम् आत्मलिङ्गात्मकम् अखिललिङ्गात्मकम् अग्निसोमात्मकम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् धर्मस्थलक्षेत्रवरपरं ज्योतिम् धर्मस्थलक्षेत्रवरपरं ज्योतिम् धर्मस्थलक्षेत्रवरपरं ज्योतिम्। ॐ नमः सोमाय च सौम्याय च भव्याय च भाग्याय च शान्ताय च शौर्याय च योगाय च भोगाय च कालाय च कान्ताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च।